श्री द्वादशादित्यध्यानश्लोक द्वादशादित्य, द्वादशादित्य धाता आर्यम मित्रः वरुणः इन्द्रः विवस्वान् त्वष्टा विष्णुः अंशुमान् भगः पूषा पर्जन्यः धाता श्लोक धाता कृतस्थळी हेतिर्वा सुखीतकृन्मुने पुलस्त्युस्तुं भुरुरिति मधुमासं नयन्त्यमी धाता शुभस्य मे धाता भूयो भूयोऽपि भूयसः रश्मिजालसमाश्लिष्टः तमस्तोमविनाशनः आर्यमध्यानश्लोकः आर्यमापुलहोत्थौजः प्रहेति पुञ्जकीस्थळी नारदः कच्छरश्च नयन्त्येते स्म माधवम् मेरुशृङ्गान्तरचरः कमलाकरबान्धवः आर्यमातु सदा भूत्यै भूयस्यै प्रणतस्य मे मित्रः ध्यानश्लोकः मित्रोत्रिः योधा तक्षको मेनकाः रतस्वन इति ह्येते शुक्रमासं नयन्त्यमी निशानिवारणपटुः उदयादृक्कृताश्रयः मित्रोऽस्तु मम मोदाया तमस्तोमविनाशनः वरुणध्यानश्लोक वसिष्ठो रम्भा सहजन्यस्तताहुः शुक्रश्चित्रस्वनश्चैव शुचिमासं नयन्त्यमी अर्चिर्माली प्रतापवान् कालभूतः कामरूपो ह्यरुणः सेव्यते मया इन्द्रः इन्द्रो विश्वावसुः श्रोता एलापत्तस्तथा गिराः प्रम्लेचारक्षसो वर्यो नभो मासं नयन्त्यमी सहस्ररश्मिसंवीतम् इन्द्रं वरदा माश्रये शिरसा प्रणमाम्यद्याश्रेयो वृद्धिप्रदायकम् विवस्वान् ध्यानश्लोकः विवस्वानुग्रसेनश्च व्याघ्र आसारणो भृगुः अनुम्ले चहा शङ्खपालो नभस्याख्यं न यन्त्यमी जगन्निर्माणकर्तारं सर्वदिग्वाप्ततेजसं नभोग्रहमहादीपं विवस्वंतं नमाम्यहं। माम्यहम् त्वष्ठाध्यानश्लोक त्वष्ठारुचि कतना यहाँ कम बड़ा ख्यास थे ब्रह्मा पे तो तथा तजित दृष्टा राष्ट्र इशंभरा त्वष्ठा शुभाया में पोया शिष्ठा वड़ी शिल्पकरो न न धातुरूपा प्रभाकरा विष्णु ध्यान श्लोक। विष्णुरश्वतरोरंभा सूर्यवर्चाश्च सत्यजित् विश्वामित्रोमखापेता मखापेता। नयन्त्यमी भानुमण्डलमध्यस्तम् वेदत्रयनिषेवितम् गायत्रीप्रतिपाद्यम् तं विष्णुं भक्त्या न माम्यहम् माम ध्यानश्लोक अथांशुः ऋतसेनस्तथोर्वशी विद्युच्छत्रुर्महाशङ्कः सहोमासं नयन्त्यमी सदाविद्रावणरतो जगन्मङ्गलदीपकः मुनीन्द्रनिवहस्तुत्यो भूतिदोंशुर्भवेन्मम भगः ध्यानश्लोक बगहस्फूर्जोरिष्ठनेमिः ऊर्ण आयुश्च पञ्चमः कर्कोटकः पूर्वचित्ति पौषमासं नयन्त्यमी तिथिमास च वत्सरायनयोरपि गिकानाञ्चयः कर्ता भगो भाग्यप्रदोऽस्तु मे पूषध्यानश्लोक

क्रतुर्वार्च्छा भरद्वाजः पर्जन्यः सेनजित्तथा विश्वश्चैरावतश्चैव तपस्याख्यं नयन्त्यमी प्रपञ्चं प्रतपन् भूयो वृष्टिर्भीर्माधयन् पुनः जगदानन्दजनकः पर्जन्यः पूज्यते मया ध्यायेत्सदा त्रिमण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः केयूरवान्मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुः धृतशङ्खचक्रः